शाश्वत अनेकार्थं नानार्थं नामम् यः प्रत्युत्पादं प्रपञ्चोपस्मं शिवं दशामासमस्तं वन्दे बुद्धाय गुरुवे नमो धर्माय धायिने नमः संघाय महते त्रिभ्योऽपि सततं नमः रत्नत्रयं मे शरणं सर्वं प्रदिदिशामदं अनुमोदे जगत्पुण्यं बुद्बोधो शरण्यामि बुद्धं धर्मं गणोत्मम् बोधो चित्तं करोमि स्वपादप्रसन्नम् उत्पादयामि वरबोधिचित्तं निमन्त्रामहं सत्त्वम् इष्टाचरिष्यवर्बोधिचारिकम् भवयं जगतो हिताय देशना सर्वपापानां पुण्यानां च अनुमोदनां कृतो वासं चरिष्यामि आराष्टाङ्गिकपोषणम्।